चायोषा पद्मिनी प्रिये सकलारोग्यप्रदाते हर्षवल्ली निवासाय अखिलाण्ड नायके उत्तिष्ठो चाये स उत्तिष्ठ उषयोज्ज्वला उत्तिष्ठ पद्मिनी कान्ता त्रैलोक्यं मङ्गलं कुरु। त्रिमूर्तिरूपलोकेश कमलद्वयधारिणे सप्ताश्वरथमारूढं छायायुक्तरविं भजे। सुरेशं स्तोत्रगम्यं च जगदानन्दकारकम् श्रीसूर्यदेवदयिते तव सुप्रभातम्। समस्त जगतामूर्तिं नाशयन् पाति सर्वदा आयुर्ददाति सविता दद्यान्नो वन्दनं सदा। तव नाम जपे नित्यं चार्ति न भयमु श्रीसूर्यदेवदयिते तव सुप्रभातम्। चित्ते करोमि सवितारमनन्तमाद्यम् रक्ताम्बराभरणभूषितमत्तमूर्तिम् सम्पुल्लपद्मविलसत्करपद्मजं त्वाम् श्रीसूर्यदेवदयिते तव सुप्रभातम्। सप्ताश्ववल्लभ विशिष्टतनुं सदाहम् प्रफुल्लाब्जहस्तं प्ररोचं तमर्कम् त्रयीवेदमात्यन्तशून्यं दिनेशम् श्रीसूर्यदेवरदयिते तव सुप्रभातम्। महेन्द्र प्रतिष्ठा क्रिया सुप्रसन्नम् तमादित्यमारोग्यदातारमीडे जगज्जन्म हेतुस्त्वमेनासि देवा श्रीसूर्यदेवरविभो तव सुप्रभातम्। त्वया पाल्यते हेष्य लोको महात्मन् तथा कालरूपे लयं याति विश्वम् चैत्यो मणे त्वां सदा भावयाः श्रीसूर्यदेवरविभो तव सुप्रभातम्। तमुच्यस्थमर्कं महर्षि प्रगीतम् द्विजैर्देव सङ्घैः सदा भावितं तम् त्रिसन्ध्यास्वजस्त्रं भजे भानुमन्तम् श्रीसूर्यदेवदयिते तव सुप्रभातम्। सप्ताश्ववल्लभ विशिष्टतनुं सदाहम् प्रफुल्लाब्जहस्तं प्ररोचं तमर्कम् त्रयीवेदमात्यन्तशून्यं दिनेशम् श्रीसूर्यदेवरदयिते तव सुप्रभातम्। महेन्द्र प्रतिष्ठा क्रिया सुप्रसन्नम् तमादित्यमारोग्यदातारमीडे जगज्जन्म हेतुस्त्वमेनासि देवा श्रीसूर्यदेवरविभो तव सुप्रभातम्। त्वया पाल्यते हेष्य लोको महात्मन् तथा कालरूपे लयं याति विश्वम् चैत्यो मणे त्वां सदा भावयाः श्रीसूर्यदेवरविभो तव सुप्रभातम्। तमुच्यस्थमर्कं महर्षि प्रगीतम् द्विजैर्देव सङ्घैः सदा भावितम्।